ब्रह्मदो पूर्णन्दधादे मधव्यो दाने दे एकदा ब्रह्मणो वरदे कदेवैन यजमान आयुस्तेजो दाति कल्याणाङ्कुरयात्राजरामदासप्रदाय वेङ्कटनाथाय नरेशाय मङ्गलं मङ्गलाजातन प्रेमदाचार्य प्रोगमेतनमेस्तु पूर्वयाचार्ये सत्कृत प्रद्युम्नाय नमः मणिगुद्धाय नमः महावनियाय नमः गार्हवत्याय नमः दक्षिणाढ्ये नमः तुभ्याय नमः तुभ्याय नमः दावानलाय नमः नत्यात्मये नमः सप्तदिक्पाय नमः इत्यग्निमलं कृत्य कुण्डस्य दक्षिणे द्वादशर्वगोर्चे ब्रह्मानन्दमन्त्रेण वाक्य चतुर्मुखं भुजद्वन्द्वं साक्षमालाकमण्डलं हेमाभं शक्तिसहितं ब्रह्मार्थ विचिन्तयेतो अमुकं ब्रह्मणे नमः इदमत्वं ब्रह्मा भव उत्तिष्ठार्घे सम्पूर्णार्चनमस्तु विष्णुगायत्र्यामृतचरुस्तालीं प्रक्षाल्य तस्मिन्नाडज परमित्वा भवो यस्य क्षयाज जिन्वधा आपो जनयधातनः स्नानानन्तरं शुद्धाजलं वस्त्रारूढार्धक्षतां समर्पयामि दिव्य श्रीचन्दनं समर्पयामि गन्धद्वारां दुरादरजां तिष्ठाङ्गरेशने ईश्वर्यं सर्वभूतानां दामयोगमस्विश्रियं तस्मिन् नानाविधा परिमल पत्रपुष्पाणि समर्पयामि पुष्पैश्च पूजयामि ओङ्गे च वाय नमः नारायणाय नमः माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः दुग्धाय नमः पुरुषोत्तमाय नमः दोक्षुदाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः मध्ये मध्ये पानीयं समर्पयामि उत्तरः भोजनं समर्पयामि हस्तो प्रक्षालयामि पादो प्रक्षालयामि नानाविध परिमल पत्रपुष्पाणि समर्पयामि धूपमाग्रापयामि अगरबत्तुलु कारण्डमारतिं मृतत्याये स्वानरमृताय जातमध्यं नविगं सम्राजमदतिन्दनानामातन्नामात्रं जनयन्त देवाः धूपमाग्रापयामि देवं चन्दनजयामि धूपदीपावन्दनं शुद्धागमनीयं समर्पयामि नैवेद्यं यदा भागः फलनिवेदनं समर्पयामि नैवेद्यं यदा भागः फलनिवेदनं समर्पयामि सुरविमुद्रया मृते कृत्य कళ్ళు మూసుకొని స్వామి కనిపించినట్టుగా చేతులు చూడు ప్రాణాయ స్వాపానాయ స్వామి జ్ఞానాయ స్వదానాయ స్వాదమా నమస్కారం చేసుకోండి స్వర్ణతాంబూలం సువర్ణ మంత్ర పుష్ప దక్షిణాం సమర్పయామి మంగళ నీరు